भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने तृतीया विभक्ति के बारे में जानकारी प्राप्त की। इसके साथ यदा, तदा इन अव्ययों के बारे में भी जानकारी प्राप्त की। इस भाग में हम यदा, तदा का और थोड़ा अभ्यास करेंगे और इसके साथ कुछ नए शब्दों का भी अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषां स्वागतम्। पूर्वतन पाठे वयं यदा तदा इत्यस्मिन् विषये अभ्यासं कृतवन्तः। इदानीं पुनः किञ्चित् अभ्यासं कुर्मः। यदा सूर्योदयः भवति तदा कमलं विकसति। यदा अहम् अमेरिका देशं गतवती तदा नयागर जलपातं दृष्टवती। यदा अहं छात्रा आसं तदा संस्कृतं पठितवती। अहं वाक्यं वदामि, भवन्तः यदा तदा इति योजयित्वा वदन्तु। मेघाः भवन्ति, मयूराः नृत्यं कुर्वन्ति। यदा मेघाः भवन्ति तदा मयूराः नृत्यं कुर्वन्ति। कोलाहलः भवति, आरक्षकाः आगच्छन्ति। यदा कोलाहलः भवति तदा आरक्षकाः आगच्छन्ति। आरक्षकः आगच्छति, चोरः धावति। यदा आरक्षकः आगच्छति तदा चोरः धावति। वसन्तकालः भवति, कोकिलः गायति। यदा वसन्तकालः भवति तदा कोकिलः गायति। सूर्योदयः भवति, अन्धकारः नश्यति। यदा सूर्योदयः भवति तदा अन्धकारः नश्यति। परीक्षा भवति, छात्रः मन्दिरं गच्छति। यदा परीक्षा भवति तदा छात्रः मन्दिरं गच्छति। जन्मदिनम् अस्ति, नूतनवस्त्रं धरति। यदा जन्मदिनम् अस्ति तदा नूतनवस्त्रं धरति। विद्युत् गच्छति, तैलदीपं ज्वालयति। यदा विद्युत् गच्छति तदा तैलदीपं ज्वालयति। अतिथिः आगच्छति, माता मधुरं करोति। यदा अतिथिः आगच्छति तदा माता मधुरं करोति। शुनकः भषति, चोरः धावति। यदा शुनकः भषति तदा चोरः धावति। इदानीं यदा तदा इति उपयुज्य वाक्यानि वदन्ति वा? भवती वदति वा? यदा प्रातः कालः भवति तदा अहं पूजां करोमि। अन्यः कः वदति? भवती वदति वा? यदा शिरोवेदना भवति तदा अहं शयनं करोमि। उत्तमम्। यदा विरामः अस्ति अहं सखी गृहं गच्छामि। उत्तमम्। भवती वदतु। यदा उत्सवः भवति तदा अहं मधुरं खादामि। उत्तमम्। भवान् वदति वा? यदा अहं शालां गच्छामि तदा पाठं पठामि। अद्य कः वासरः? अद्य सोमवासरः। एषा अद्यतनपत्रिका। एषा अद्यतनपत्रिका। अद्यतनपत्रिकां पठितवती वा? आं, पठितवती। अद्यतनपत्रिकायां कः विशेषः अस्ति? प्रधानमन्त्री विदेशं गतवान्। ओहो। अद्यतन गृहपाठं लिखितवान् वा? आम्, लिखितवान्। उत्तमम्। अद्य, अद्यतन। अद्यतन। अद्यतन बालकाः श्वस्तन पौराः। अद्यतन बालकाः श्वस्तन पौराः। श्वस्तन कार्यम् अद्य एव चिन्तयतु। श्वस्तन कार्यम् अद्य एव चिन्तयतु। श्वस्तन गृहपाठम् अद्य एव लिखतु।
श्वस्तनगृहपाठम् अद्य एव लिखतु। अद्य अद्यतन, अद्य अद्यतन, श्वः श्वस्तन, श्वस्तन श्वस्तनकार्यं, श्वस्तनगृहपाठः। श्वस्तन। ह्यस्तनपत्रिकायां संस्कृतकथा आसीत्। ह्यस्तनपत्रिकां पठितवान् वा? ह्यस्तन, ह्यः ह्यस्तन, अद्य अद्यतन। ह्यस्तनगृहपाठं लिखितवती वा? आम्, लिखितवती। ह्यस्तन। वदन्तु। अद्यतन, अद्यतन, श्वस्तन, श्वस्तन, ह्यस्तन, ह्यस्तन। आज का, कल का, इस अर्थ में अद्यतन, श्वस्तन, ह्यस्तन इन शब्दों का प्रयोग किया जाता है। अद्य, श्वः, ह्यः ये शब्द तो आप जानते ही हैं। इनके आगे तन जोड़ने से यह रूप बन जाता है। इदानीं ह्यस्तन, अद्यतन, श्वस्तन इति उपयुज्य वाक्यानि वदन्ति वा? भवती वदतु। अद्यतन अल्पाहारे मिष्टान्नम् आसीत्। उत्तमं। भवती वदतु। पत्रिकायां ह्यस्तनकथाम् अहं न पठितवती। ह्यस्तनपाठम् अहं न पठितवती। उत्तमं। ह्यस्तनपाठः उत्तमः आसीत्। उत्तमं। भवान् वदतु। अहम् अद्यतनपत्रिकां पठितवान्। उत्तमं। भारतदेशस्य पूर्वतन नाम आर्यावर्तः। लाल बहादुर शास्त्री भारतस्य पूर्वतन प्रधानमन्त्री। विवेकानन्दस्य पूर्वतन नाम नरेन्द्रः। पूर्वतन नाम नरेन्द्रः। भवान् वदतु। गौतमबुद्धस्य पूर्वतन नाम सिद्धार्थः। भवती वदतु। मुम्बईनगरस्य पूर्वतन नाम बाम्बे। उत्तमं। चेन्नैनगरस्य पूर्वतन नाम मद्रास्। इदानीन्तन बालाः बहु चतुराः भवन्ति। इदानीन्तन युवकाः परिश्रमं न कुर्वन्ति। इदानीन्तन महिलाः सर्वक्षेत्रेषु कार्यं कुर्वन्ति। इदानीम् इदानीन्तन इति उपयुज्य वाक्यानि वदन्ति वा? इदानीन्तनकाले राजशासनं नास्ति। इदानीन्तनकाले शिक्षणार्थं बहु व्ययीकुर्वन्ति। उत्तमम्। इदानीन्तनकार्यालये सङ्गणकानि भवन्ति। इदानीन्तनकाले अरण्यनाशः अधिकः भवति। भवान् वदतु। इदानीन्तनकाले जनाः गोपालनम् अधिकं न कुर्वन्ति। पूर्वतन, इदानीन्तन, पूर्वतन, इदानीन्तन। पूर्वतन, इदानीन्तन। पूर्वतनकाले पत्रिकाः न आसन्। इदानीन्तनकाले सर्वत्र पत्रिकाः सन्ति। पूर्वतन, इदानीन्तन। पूर्वतनकाले यन्त्रस्य उपयोगः अधिकः न आसीत्। इदानीन्तनकाले सर्वे यन्त्रस्य उपयोगं कुर्वन्ति। इदानीं पूर्वतन, इदानीन्तन इति उपयुज्य वाक्यानि वदन्तु। भवन्तः वदन्ति वा? पूर्वतनकाले शुद्धवायु आसीत्। उत्तमम्। इदानीन्तनकाले संस्कृतशिक्षणपद्धतिः उत्तमा अस्ति। उत्तमं। भवती वदतु। पूर्वतनकाले राजशासनम् आसीत्। भवती वदतु। इदानीन्तनकाले आधुनिकशिक्षणम् अस्ति। पूर्वतनकाले संस्कृतस्य उपयोगः अधिकः आसीत्। उत्तमम्। अद्य अहम् अत्र अस्मि। गतदिने अहं मैसूर् नगरे आसम्। गतदिने।
गतसप्ताहे मम परीक्षा आसीत्। गतमासे मम सख्याः विवाहः आसीत्। गतवर्षे मम सहोदरः विदेशं गतवान्। गतवर्षे, गतमासे, गतसप्ताहे, गतदिने, गत इति उपयुज्य वाक्यानि वदन्ति वा? भवान् वदति? गतदिने अहं चलनचित्रं दृष्टवान्। उत्तमं। भवान् वदतु। गतसप्ताहे मम गृहे पूजा आसीत्। उत्तमं। गतवर्षे वर्ल्ड कप आसीत्। भवान् वदतु। गतसप्ताहे यक्षगानम् आसीत्। हैदराबाद् नगरं। गतमासे मम विद्यालये स्पर्धा आसीत्। गतदिने मम ज्वरः आसीत्। भवती वदति? गतसप्ताहे अहं देवालयं गतवती। गतसप्ताहे मम विद्यालये परीक्षा आसीत्। गतदिने अहं ग्रन्थालयं गतवती। भवती वदति? गतसप्ताहे मम माता अस्वस्था आसीत्। बीत गए हुए दिन, सप्ताह, मास या वर्ष के बारे में जब बताएंगे तो उनसे पहले गत शब्द का प्रयोग करेंगे, जैसे गत सप्ताह, गत मासः, गत वर्षम। गत सप्ताहे मम सख्याः जन्मदिनम् आसीत्। गत सप्ताहे। आगामि सप्ताहे मम जन्मदिनं भविष्यति। आगामि। आगामि मासे दीपावली भविष्यति। आगामि मासे दीपावली भविष्यति। आगामि वर्षे नागेशः चंद्रलोकं गमिष्यति। आगामि वर्षे, आगामि वर्षे, आगामि सप्ताहे, आगामि मासे, आगामि। अहं शब्दद्वयं वदामि, उपयुज्य आगामि योजयित्वा वाक्यं वदन्तु। आगामि सप्ताहः दुर्गा पूजा। आगामि सप्ताहे दुर्गा पूजा भविष्यति। उत्तमम्। आगामि मासः परीक्षा। आगामि मासे परीक्षा भविष्यति। वर्षं निर्वाचनम्। आगामि वर्षे निर्वाचनं भविष्यति। मासः गृहे विवाहः। आगामि मासे गृहे विवाहः भविष्यति। सप्ताहः महती वृष्टिः। आगामि सप्ताहे महती वृष्टिः भविष्यति। मासः वृष्टिः न भवति। आगामि मासे वृष्टिः न भविष्यति। इदानीम् आगामि इति शब्दस्य उपयोगं कृत्वा वाक्यानि वक्तव्यानि। के वदन्ति वा? के वदन्ति? के वदन्ति? ओ, सर्वे सिद्धाः। भवती वदतु। आगामि मासे मम विद्यालये उत्सवः भविष्यति। उत्तमं। भवती वदतु। आगामि मासे मम जन्मदिनं भविष्यति। आगामि वर्षे निर्वाचनं भविष्यति। आगामि जन्मनि अहं संस्कृतपण्डिता भविष्यामि। अस्मिन् जन्मनि अपि भविष्यति। आगामि सप्ताहे अहं प्रवासार्थं विदेशं गमिष्यामि। आगामि मासे मम सख्याः जन्मदिनम् अस्ति। आगामि मासे मम भ्राता विदेशं गमिष्यति। आगामि मासे मम परीक्षा भविष्यति। ओ, आगामि मासे मम गृहे कार्यक्रमः भविष्यति। आगामि संवत्सरस्य नाम तारणः। उत्तमम्। आगामि जन्मम् अस्ति वा न इति अहं न जानामि। न जानाति। आगामि सप्ताहे मम गृहे पूजा भविष्यति। उत्तमम्। ऐसे ही आने वाले दिन, सप्ताह, मास या वर्ष के बारे में बताने में आगामी शब्द का प्रयोग किया जाता है, जैसे आगामी सप्ताहः, आगामी मासः, आगामी वर्षम्। अद्य अहं मन्दिरं गतवती। तत्र पूजा
प्रचलति स्म, पूजा प्रचलति स्म। अनन्तरम् उद्यानं गतवती, उद्यानं। तत्र बालकाः क्रीडन्ति स्म, बालकाः क्रीडन्ति स्म। बालिकाः गायन्ति स्म, बालिकाः गायन्ति स्म। ज्येष्ठाः सम्भाषणं कुर्वन्ति स्म, ज्येष्ठाः सम्भाषणं कुर्वन्ति स्म। एकः युवकः लिखति स्म, एकः युवकः लिखति स्म, केचन पठन्ति स्म। गच्छति गच्छति स्म, गच्छति गच्छति स्म। पठति लिखति खादति उत्तिष्ठति उपविशति हसति हसति स्म। गच्छति गच्छति स्म, करोमि करोमि स्म, पठामि अहम् अद्य पठामि स्म, तदा विद्युत् गता। अहं पठामि स्म, विद्युत् गता। अहं मार्गे गच्छामि स्म, एक सर्पं दृष्टवती। गच्छामि स्म, पठामि स्म, लिखामि लिखामि, वदामि हसामि उत्तमम्। गच्छति गच्छति स्म, गच्छति स्म। गच्छति इति वर्तमानकालस्य क्रियापदम् अस्ति। अत्र स्म इति शब्दस्य योजनेन भूतकालस्य अर्थः भवति। गच्छति गच्छति स्म, पालयति पालयति स्म। रामः राज्यं सम्यक् पालयति स्म। अनुश्री बाल्ये बहु रोदनं करोति स्म। नागेशः बाल्ये बहु क्रीडति स्म। तानसेनः सम्यक् गायति स्म, गायति स्म, पठति स्म, लिखति स्म। स्म इति शब्दस्य योजनेन भूतकालस्य अर्थः भवति। करोमि स्म, लिखामि स्म, गच्छन्ति स्म, सर्वम्। अहम् इदानीं वाक्यं वदामि, तत्र स्म इति योजयित्वा पुनः तद्वाक्यं वदन्तु। भोजः धारानगरं पालयति। उत्तमम्। ब्रिटिश् जनाः भारते शासनं कुर्वन्ति। हरिश्चन्द्रः सर्वदा सत्यं वदति। माता उपदेशं करोति। पिता पूजां करोति। बाल्ये वयं क्रीडामः। सैनिकाः युद्धं कुर्वन्ति। उत्तमम्। वयं सर्वदा क्रीडामः। वयं सर्वदा निद्रां कुर्मः। उत्तमम्। क्रियापद के लट लकार के रूपों के आगे स्म जोड़ने से वह क्रियापद भूतकाल का अर्थ देता है। वयम् इदानीम् एकं सुभाषितं शृणुमः। दानेन पाणिः न तु कंकणेन, स्नानेन शुद्धिः न तु चन्दनेन।
न तु कङ्कणेन स्नानेन शुद्धिः न तु चन्दनेन मानेन तृप्तिः न तु भोजनेन ज्ञानेन मुक्तिः न तु मुण्डनेन अस्माभिः श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। पाणिः पाणिः हस्तः पाणिः दानेन शोभते दानेन शोभते कंकणेन न केवलं कंकणेन पाणिः न शोभते दानेन शोभते। शरीरस्य शुद्धिः चन्दनलेपनेन केवलं न भवति अपितु स्नानेन भवति। केवलं भोजनकरणेन तृप्तिः न भवति मानेन अभिमानेन तृप्तिः भवति। मुण्डनेन मुक्तिः न प्राप्यते केवलं मुण्डनेन मुक्तिः न प्राप्यते ज्ञानेनैव मुक्तिः प्राप्यते। हाथ की शोभा दान करने से ही बढ़ती है, न कि कंगन आदि गहने पहनने से। शरीर की शुद्धता तो स्नान करने से ही होती है, न कि चंदन आदि सुगंधित पदार्थों के लगाने से। तृप्ति तो मान सम्मान या प्रतिष्ठा से ही मिलती है, न कि भोजन करने से। ठीक उसी प्रकार सर मुंडवाने से किसी को मुक्ति नहीं मिलती, मुक्ति तो मिलती है ज्ञान से। अहम इदानीम एकां कथां वदामि सावधानेन शृण्वन्तु। पूर्वं कलिंगदेशे सत्यगुप्तः नाम एकः महाराजः आसीत्। तस्य पुत्रः कमलापीडः। कमलापीडः अतीव बुद्धिमान् चतुरः, किन्तु सः बहु अहंकारी आसीत्। सः महाराजमपि उपहसति स्म, हमेव पंडितः इति। पुत्रस्य स्वभावं दृष्ट्वा महाराजः बहु दुःखितः आसीत्। महाराजस्य बहु दुःखमस्ति। किमर्थं मम पुत्रः बहु अहंकारी अस्ति इति महाराजस्य दुःखम् आसीत्। कदाचित् राजकुमारः महाराजसमीपम् आगत्य पृष्टवान्, अस्माकं समीपे महत् सैन्यमस्ति, सैन्यस्य का आवश्यकता, वृथा धनव्ययः भवति इति। तदा महाराजः वदति, पुत्रं वदति, युद्धकाले सैन्यस्य बहु आवश्यकता अस्ति। सैन्यस्य पोषणार्थं धनव्ययं कुर्मः चेत् हानिः नास्ति। युद्धकाले सैन्यस्य आवश्यकता अस्ति इति। अनन्तरं राजकुमारः वदति, युद्धकाले यदि धनं दद्मः बहवः सैनिकाः लभ्यन्ते, इदानीं सैन्यपोषणस्य आवश्यकता नास्ति इति। तदा महाराजः किमपि न वदति। तस्मिन् दिने रात्रौ महाराजः पुत्रम् आह्वयति, किञ्चित् आहारं स्वीकरोति, एकत्र स्थापयति। महाराजः पुत्रं वदति, काकान् आह्वयतु। तदा राजकुमारः वदति, किं भवान् मूर्खः वा, रात्रिसमये काकाः आगच्छन्ति वा इति पृच्छति। तदा महाराजः वदति, अन्नं दत्तं चेतपि यथा रात्रिसमये काकाः न आगच्छन्ति, तथा युद्धकाले धनं दद्मः चेतपि सैनिकाः न लभ्यन्ते।
सैन्यस्य पोषणार्थं धनं व्यर्थं न भवति इति वदति। तदा राजकुमारस्य दुःखं भवति। राजकुमारः स्वस्य अविवेकं ज्ञातवान्, पितुः समीपे क्षमां प्रार्थितवान्। सर्वे कथायाः अर्थं ज्ञातवन्तः वा? आम्, ज्ञातवन्तः। धन्यवादाः। नमो नमः। नमो नमः।